श्री शिवानन्दलहरी ऐङ्कार ह्रीङ्कार रहस्ययुक्त श्रीङ्कार गूढार्थ महाविभूत्या ओङ्कार मर्म प्रतिपादिनीभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कलाभ्यां चूडालङ्कृत शशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्याम् अस्तोकत्रिभुवनः शिवाभ्यां हृदि पुनर्भवाभ्याम् आनन्दस्फुरदनुभवाभ्यां नतिरियम् घलन्ति शम्भो त्वत् चरितसरितः किल्बिषरजः दलन्ति दीकुल्या सरनिषु पतन्ति विजयताम् दिशन्ति संसार भ्रमणपरितापोपशमनम् वसन्ति मच्चेतो हृदभुवि शिवानन्दलहरी त्रयीवेद्यं हृद्यं त्रिपुरहरमाध्यं त्रिनयनं जटाभारोदारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदय भावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधाः क्षूत्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् हरिब्रह्मादीनाम् अपि निकटभाजामसुलभम् चिरं याचे शम्भो शिव तव पदाम्भोजभजनम् स्मृतौ शास्त्रे वैद्ये शकुनकविता गानपणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्व चतुरः कथं राज्ञां प्रीतिः भवति मयि कोऽहं पशुपते पशु मां सर्वज्ञ प्रतितकृपया पालय विभो घटो वा मृत्पिण्डोऽपि अनुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनम् वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोः भज परमसौख्यं व्रजसुधीः मनस्ते पादाब्जे निवसतु वच स्तोत्रपणितौ करौ चाभ्यर्चायां श्रुतिरपि कथा कर्णनविदौ तव ध्याने बुद्धिः नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः यथा बुद्धिः शुक्तौ रजतमिति काचाश्मनिमणिः जले पैश्चे क्षीरं भवति मृगतृष्णासु सलिलम् तथा देवभ्रान्त्या भजति भवदन्यं जडजनः महादेवेशं त्वां मनसि च नमत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः
समर्प्यैकं चेतः सरसिजमुमानाथ भवते सुखेनावस्थातुं जन इह न जानाति किमहो नरत्वं देवत्वं नगवनमृगत्वं अशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननम् सदा त्वत्पादाब्ज स्मरण परमानन्दलहरी विहारासक्तं चेत् हृदयमिह किं तेन वपुषा वटुर्वा गेही वा यतिरपि जटी वा तदितरः नरो वा यः कचित् भवतु भव किं तेन भवति मदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि वने वादृशिकरे जले वा वह्नौ वा वसतु वसते किं वद फलम् सदा यस्यैवान्तः करणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितम् मदन्यः को दीनः तव कृपण रक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षा नो चेत् किं न हरसि भवद्ध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करणखमुखेनैव लुलितम् विरिञ्चिद्दीर्घायुः भवतु भवता तत्परशिरः चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलम् कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां निलिम्पानां श्रेणिः निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः
कियद्वा दाक्षिण्यम् तव शिवमधाशा च कियती कदा वामद्रक्षाम् वहसि करुणापूरितदृशा दुराशा भूयिष्टे दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत् तव शिव कृतार्थाः खलु वयम् सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशाशाकाशु अटति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदय कपिमत्यन्तचपलम् दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवससन्मार्गघटितां स्मरारे मच्चेतः स्फुटपटकुटीं प्राप्य विशदां जय स्वामिन् शक्त्या सह शिवगणैः सेवित विभो प्रलोभाद्यैरर्ता हरनपरतन्त्रोधनि गृहे प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते इमं चेतश्चोरम् कथमिह सहे शङ्कर विभो तवाधीनं कृत्वा मय निरपराधे कुरु कृपाम् करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्केदं कथमिह सहे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः स्तवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केलिभिः मदकलमहोक्षस्य ककुधी स्थितं नीलग्रीवं त्रिनयनमुमाश्लिश्च वपुषम् कदा त्वां पश्येयं करधृतमृगं खण्डपरशुम् कदा वा त्वां दृष्ट्वा गिरिश तव भव्याङ्घ्रियुगलम् गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्याग्राय स्फुटजलजगन्धान् परिमलान् आलभ्यां ब्रह्माद्यैः मुदमनुभविष्यामि हृदये करस्ते हेमाद्रौ गिरिशनिकटस्ते धनपतौ गृहस्ते स्वर्भुजा अमरसुरभि चिन्तामणिगणे शिरस्ते
शीतांशौ चरणयुगलस्ते किल शुभे कमर्थं दास्येऽहं भवतु भवदर्थं मम मनः सारूप्यं तव पूजने शिव महादेवेति संकीर्तने सामीप्यं शिव भक्ति दुर्यजनता सांगद्य संभाषणे सालोक्यं च चराचरात्मगदनु ध्याने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम् त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहं त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो वीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोकगुरो मदीय मनसः सौख्योपदेशं कुरु वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मदान्नपचने बर्हिर्मुखाध्यक्षता पात्रे काञ्चन गर्भदास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो नालं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतां चराचरगणान् बाह्यस्थितान् रक्षितुम् सर्वामर्त्यपलायनौषधमति ज्वालाकरं भीकरं निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया ज्वालोग्रः सकलामरातिभयदः क्ष्वेलः कथं वा त्वया दृष्टः किं च करे धृतः करतले किं पक्वजम्बूफलम् जिह्वायां निहितच्च सिद्धगुटिका वा कण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन्वद नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमपि आलोकनं मादृशाम् स्वामिन्नस्थिरदेवतानुसरन् आयासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवत् धैर्यं चेदृशमात्मनस्थितिरियं चान्यैः कथं लभ्यते भ्रश्यद्देवगणं त्रसन्मुनिगणं नश्यत् प्रपञ्चं लयं पश्यन् निर्भय एक एव विहरति आनन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकल श्रेयः प्रदोद्योगिनः दृष्टादृष्टमतोपदेशकृतिनः बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदमृत आपूर्णे प्रसन्ने मनः कुम्भे साम्बतवाङ्घ्रिपल्लवयुगम् संस्थाप्य संवित्फलम् सत्वं मन्त्रमुदीरयन् निज शरीर आकार शुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन्
आम्नायाम्बुदिमादरेण सुमनः सङ्घासमुद्यन्मनः मन्तानं दृढभक्तिरज्जुसहितं कृत्वा मतित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शितसुधा मूर्तिः प्रसन्नः शिवः सोमः सद्गुणसेवितो मृगधरः पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेत् आनन्दपातो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तथा जायते धर्मो मे चतुरङ्ग्रिकः सुचरितः पापं विनाशं गतं कामक्रोधमदादयो विगलिताः कालासुखाविष्कृतः ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदाशिवस्य चरित अम्बोराशि दिव्यामृतैः हृत्के धारयुताश्च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेशभीतिः कुतः पापोत्पात विमोचनाय रुचिः ऐश्वर्याय मृत्युञ्जय स्तोत्र ध्यान नति प्रदक्षिण सपर्या आलोकनाकर्णने जिह्वा चित्त शिरोङ्घ्रिहस्तनयन श्रोत्रैरहं प्रार्थितः मामाज्ञापय तन्निरूपय मुहुः मामेव चः गाम्भीर्यं परिखापदं घनधृतिः प्राकार उद्यद्गुण स्तोमश्चाप्तबलं गणेन्द्रियचयः द्वाराणि देहे स्थितः विद्यावस्तु समृद्धिरित्य किल सामग्री समेते सदा दुर्गातिप्रिय देव मामकमनो दुर्गे निवासं कुरु मा गच्छ त्वमितस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन्नादिकिरात मामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगा मदजुषः मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि करलग्नमृगः करीन्द्रभङ्गः गणशार्दूलविखण्डनोस्तजन्तुः गिरिशो विशधाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः छन्दश्शाकिशिकान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनिकेतभेदिनि सुधा सारैः फलैर्दीपिते चेतः पक्षिशिखामनेत्यजवृता सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु आकीर्णेन खराजिकान्तिविभवैः उद्यत्सुधा वैभवैः आदौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्त
भक्तिवधू गणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजा नाथाङ्घ्रिसौधान्तरे शम्भुध्यान वसन्त सङ्किनिहृत् आरामेकजीर्णच्छदाः स्रस्ता भक्तिलता चटा विलसिताः पुण्यप्रवालश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी संवित्पलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनि स्वान्ताम्बुजाताश्रयम् स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतम् शम्भुध्यान सरोवरं व्रजमनो हंसावतं सस्थिरम् किं क्षूत्राश्रय पल्वलभ्रमण सञ्चातश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपदाम्बोजालवालोद्यता स्थैर्योपग्नमुपेत्य भक्तिलतिका शाकोपशाकान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्ट फलप्रदा भवतु मे सत्कर्म संवर्धिता सन्ध्यारम्भ विजृम्भितं श्रुतिशिरः स्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितम् भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम् भृङ्गी चानटनोत्कटः करिमद ग्राही स्फुरन्माधव आह्लादो नादयुतो महासितवपुः पञ्चेषु नाचादृतः सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरताम् श्रीशैलवासी विभुः कारुण्यामृतवर्षिणं घनविपत् ग्रीष्मच्छिदाकर्मटं विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिम् नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः आकाशे नशिकी समस्तपणिनां नेत्राकलापीनतान् अनुग्राहि प्रणवोपदेशनिनदैः केकीति योगीयते श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे सन्ध्याघर्मदिनात्ययो हरिकर आघात प्रभूतानक द्वानो वारिदघर्जितं दिविशदां दृष्टिच्छटा चञ्चला भक्तानां परितोषबाष्पविततिः वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे आध्यायामि तेजसे श्रुतिपदैः वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयाय किल योगिभिः सुरगणैः गेयाय मायाविने संयत्ताण्डव सम्भ्रमाय जटिने सेयं नतिः शम्भवे
नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्ष चिन्मूर्तये माया सृष्ट जगत्त्रयाय सकल आम्नायान्त संचारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयं नतिशम्भवे नित्यं स्वोदरपोषणाय सकलान् उद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो मज्जन्मान्तरपुण्यपाकबलतः त्वं सर्वान्तरः तिष्ठस्येव हि तेन वा पशुपते ते रक्षणीयोऽस्म्यहम् एको वारिज बान्धवक्षितिनभः व्याप्तं तमो मण्डलम् भित्त्वा लोचन गोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेद्यः किं न भवस्य हो घनतरम् कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनतप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम् रोधस्थोयहृदश्रमेण पथिकः छायां तरोर्वृष्टितः भीतस्वस्थगृहं गृहस्थमतिथिः दीनः प्रभुं धार्मिकम् दीपं सन्तमसाकुलश्च शिखिनं शीतावृतस्त्वं तथा चेतः सर्वभयापहं व्रजसुखं शम्भोः पदाम्बोरुहम् अंकोलं निज बीज सन्ततिः अयस्कान्तोपलं सूचिका साध्वी नैज विभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभम् प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते आनन्दाश्रुभिरातनोति पुलकम् नैर्मल्यतश्चादनम् वाचा शङ्खमुखे स्थितैश्च जठरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषः रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति मार्गावर्तितपादुका पशुपतेः अङ्गस्य कूर्चायते गण्डूशाम्बुनिषेचनं पुररिपोः दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किं न करोत्यहो वनचरः भक्तावतंसायते वक्षस्ताडनमन्तकस्य कठिन अपस्मारसम्मर्दनम् भूपृत्पर्यटनं न मत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपद द्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणम् शम्भो सदाङ्गीकुरु वक्षस्ताडन शङ्खया विचलितः वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृत आश्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम्
क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान् मामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविध परितोष बाष्पपूर स्फुटपुलकाङ्कित चारुभोगभूमिम् चिरपदपलकाङ्क्षि सेव्यमानां परमसदाशिव भावनां प्रपद्ये अमितमुदमृतं मुहुर्दुहन्ति विमलभवत्पदघोष्ठमावसन्ति सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकाम् जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम् अर्हसि रहसि स्वतन्त्र बुद्ध्या वरिवसितुं सुलभः प्रसन्नमूर्तिः अगणित बलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति आरूढ भक्ति गुण कुञ्चित भावचाप युक्तैः शिव स्मरण भान गणैरमोघैः निर्जित्य किल्बिषरिपून् विजयी सुधीन्द्रः सानन्दमावहति सुस्थिर राजलक्ष्मीम् ध्यानाञ्जनेन समवेक्ष्य तमः प्रदेशम् भित्त्वा महाबलिभिरीश्वर नाम मन्त्रैः दिव्याश्रितम् भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिव ते कृतार्ताः भूधारतामुदवहत्यदपेक्षया श्री भूधार एव किमतः सुमते लभस्व केदारमाकलितमुक्तिमहौषधीनां पादारविन्द भजनं परमेश्वरस्य आशापाशक्लेश दुर्वासनादि भेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशाशाटीकस्य पादारविन्दम् चेतः पेटीं वासितां मे तनोतु कल्याणिनं सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यं चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतः समस्त जगतां वृषभाधिरूढ भक्तिर्महेश पद पुष्करमावसन्ति कादम्बिनीव कुरुते परितोषवर्षम् सम्पूरितो भवति यस्य मनस्तटाकः तज्जन्म सस्यमखिलं सफलं च नान्यत् बुद्धिस्थिरा भवितुमीश्वर पादपद्म सक्तावधूर्विरहिणीव सदा स्मरन्ति सद्भावना स्मरण दर्शन कीर्तनादि सम्मोहितेव शिवमन्त्र जपेन विन्ते सदुपचार विधिष्वनुबोधितां सविनयां सुहृदं समुपाश्रितां मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव नित्यं योगि मनः सरोजदल सञ्चारक्षमस्त्वत्क्रमः शम्भो तेन कथं कठोरयमराट् वक्षः कवाटक्षतिः अत्यन्तं मृदुलं त्वदङ्घ्रियुगलं हा मे मनश्चिन्तयत् एतल्लोचन गोचरं कुरु विभो हस्तेन संवाहये
येष्यत्येष जनिम् मनोऽस्य कठिनम् तस्मिन्नटानीतिमत् रक्षायै गिरिसीम्नि कोमलपद न्यासः पुराभ्यासितः नो चेत् दिव्यगृहान्तरेषु सुमनः तल्पेषु वेद्यादिषु प्रायः सत्सु शिलातलेषु नटनम् शम्भो किमर्थम् तव कञ्चित् कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चित् ध्यानसमाधिभिश्च नतिभिः कञ्चित् कथाकर्णनैः कञ्चिदवेक्षणैश्च नुतिभिः कञ्चित् दशामीदृशीम् यः प्राप्नोति मुदा त्वदर्पितमना जीवन् स मुक्तः खलु बाणत्वम् वृषभध्वमर्दवपुषा भार्यात्वमार्यापते गोणित्वम् सकिता मृदङ्गवहता चेत्यादिरूपम् ददौ त्वत्पादे नयनार्पणम् च कृतवान् त्वद्देहभागो हरिः पूज्यात् पूज्यतरः स एव हि न चेत् को वा तदन्योऽधिकः जनन मृतियुतानाम् सेवया देवतानाम् न भवति सुकलेशः संशयो नास्ति तत्र अजनिममृतरूपम् साम्बमीशम् भजन्ते यैह परमसौख्यम् ते हि धन्या लभन्ते शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणदुर्याम् बुद्धिकन्याम् प्रदास्ये सकलभुवनबन्धो सच्चिदानन्द सिन्धो सदय हृदय गेहे सर्वदा संवसत्वम् जलधि मथन दक्षः नैव पातालभेदी न च वनमृगयायाम् नैव लुब्धः प्रवीणः अशनकुसुमभूषा वस्त्रमुख्याम् सपर्याम् कथय कथमहम् ते कल्पयानीन्दुमौले पूजा द्रव्य समृद्धयो विरचिताः पूजाम् कथम् कुर्महे पक्षित्वम् न च वाकिटित्वमपि न प्राप्तम् मया दुर्लभम् जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहम् विभो न ज्ञातम् हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा अशनम् गरलम् पणीकलापः वसनम् चर्म च वाहनम् महोक्षः मम दास्यसि किमस्ति शम्भो तव पादाम्बुज भक्तिमेव देहि यदा कृताम्भोनिधि सेतुबन्धनः करस्थलाध कृतपर्वताधिपः भवानि ते लङ्कित पद्मसम्भवः तथा शिवाचास्तव भावनक्षमः नतिभिर्नुतिभिस्त्वमीश पूजा विधिभिर्ध्यान समाधिभिर्न तुष्टः धनुषा मुसलेन चाश्मभिर्वा वदते प्रीतिकरम् तथा करोमि वचसा चरितम् वदामि शम्भोः अहमुद्योगविधासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवम् नमामि आद्या विद्या हृद्गता निर्गतासीत् विद्या हृद्या हृद्गता त्वत्प्रसादात् सेवे नित्यम् श्रीकरम् त्वत्पदाब्जम् भावे मुक्तेर्भाजनम् राजमौले
दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तम् गौरीश मामिह समुद्धर सत्कटाक्षैः सोमकलाधरमौलौ कोमलगणकन्धरे महामहसि स्वामिनि गिरिजानाथे मामकहृदयं निरन्तरं रमताम् तारसनाथे नयने तावेव करौ स एव कृतकृत्यः यायेयौ यो भर्गम् वदति क्षेते सदार्चत स्मरति अतिमृतुलौ मम चरणौ अतिकठिनं ते मनो भवानीश इति विचिकित्सां सन्त्यज शिव कथमासीत् गिरौ तथा प्रवेशः धैर्याङ्कुशेन निभृतम् रभसाधाकृष्य भक्तिशृङ्खलया पुरहर चरणालाने हृदयमदीपम् बदान चिद्यन्त्रैः प्रचरत्यभितः प्रगल्भवृत्त्या मदवानेश मनः करीगरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्तानुपदं दृढं नयामुम् सर्वालङ्कारयुक्तां सकलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषामुपगतविनयां द्योतमानार्तरेकां कल्याणीं देवगौरी प्रिय मम कविता कन्यकां त्वं गृहाण इदं ते युक्तं वा परमशिव कारुण्यजलदे गतौ तिर्यग्रूपम् तव पदशिरो दर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालमहं प्रवच्मि न मृषा देवा विरिञ्चादयः स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः माहात्म्याग्रविचारणप्रकरणे दानातुशस्तोमवत् दूतास्त्वां विदुरुत्तमोत्तमफलम् शम्भो भवत्सेवकाः इति श्रीमत् शङ्कराचार्य विरचित श्री शिवानन्दलहरी स्तोत्रम् सम्पूर्णम्।